දේව කතා. සිය නිවසට වඩින ලක්ෂ්මී මෑණියන් පිළිගැනීම වෙනුවෙන් කොජගරී පූජා පැවැත්වෙන අතිශය බලගතු ශරත් පූර්ණිමා දිනය අදට යෙදිලා තියෙනවා. මේ ශරත් පූර්ණිමා දිනයේදී චන්ද්‍රයා දිස් වෙන්නේ ෂෝඩස කලා පරිපූර්ණ පූර්ණ චන්ද්‍රයා ලෙසින් වන අතර, සඳ කිරණින් දිව්‍යමය ශක්තියින් ලබාගත හැකි වසරේ එකම රාත්‍රිය වන්නේද අද දින රාත්‍රියයි. අද රැයේදී ලක්ෂ්මී මෑණියන් වෛකුණ්ඨයේ සිට සිය ධවල බකුසු වාහනයෙන් මනුලොව වටා සංචාරය කරමින් මෙදින රැය පහන් වනතුරු නිදි නොලබ තම ගුණ සිහි කරන බැතිමතුන්ට ධනය සහ සෞභාග්‍ය ප්‍රදානය කර ඔවුන්ගේ සියලුම දුක් කරදර දුරු කරන බව විශ්වාස කරනවා. එසේම අතීතයේ මගධයේ විසූ වලිත් නම් අතිශය දුප්පත් බ්‍රාහ්මණයා මෙදින රැය පුරා නිදි නොලබ ලක්ෂ්මී මෑණියන් වෙනුවෙන් උපවාස කිරීමෙන් මහා ධනවතෙකු වූ කතා පුවත හින්දු පුරාණ ග්‍රන්ථවල සඳහන් වෙනවා. ඉතින් ඔයත් ප්‍රශ්න පිට ප්‍රශ්න එන, අතේ සතේ නැති ගොඩක් අමාරු කාලෙක ඉන්නවා නම්, අද රාත්‍රියේදී මේ දේ ඔයා අනිවාර්යයෙන්ම කරන්න ඕනේ. ඒ නිසාමයි ඉන්දියානු ජනතාව මිල මුදල් ලබා ගැනීම උදෙසා මෙදින රැය පුරා ශ්‍රවණය කරන මහා පුදුමාකාර ප්‍රතිඵල දෙන ලක්ෂ්මී මෑණියන්ගේ බලගතුම මන්ත්‍රයක් අද දේවකතා YouTube නාලිකාවෙන් ඔයාලට ගෙනාවේ. ඉතින් අද රාත්‍රියේදී ලක්ෂ්මී මෑණියන් මනුලොවටම පැමිණ තම බැතිමතුන්ගේ සියලු ආශාවන් සපුරන නිසා, අද මේ බලගතු රාත්‍රියේදී මේ බලගතු මන්ත්‍රය ශ්‍රවණය කරලා ඔයාගේ සියලු අගහිඟකම් දුරු කරවා ගැනීමට උතුම් මහා ලක්ෂ්මී මෑණියන්ගේ ආශිර්වාදය නෙසකෙන්ම ලබා ගන්න පුළුවන්. අද මුළු රෑ පුරාම නිද නොලබා ඔයාට පුළුවන් උපරිම වාර ගණනක් මේ මන්ත්‍රය ශ්‍රවණය කරන ගමන් ලක්ෂ්මී මෑණියන්ගේ රුවගුණ මෙනෙහි කරන්න. ඒ වගේම ඔයාගේ මුදල් ගැටලුවත් ලක්ෂ්මී මෑණියන්ට හිතින්ම කියන්න. ඔයා මේ දේ අද හරියටම කළොත්, ඔයා හීනකින්වත් හිතන්නේ නැති විදිහට ඔයාගේ ජීවිතේ හැමදේම එක රැයකින් ප්‍රාතිහාර්යයක් විදිහට වෙනස් වෙන විදිහ ඔයාට ඇස්පනා පිටම දකින්න ලැබෙන එක නම් ඉරහඳ වගේ විශ්වාසයි. ඒ ගැන නම් කිසිම සැකයක් තියාගන්න එපා. ඉතින් ඔයාගේ හිතේ තියෙන හැම ප්‍රාර්ථනාවක්ම උතුම් මහා ලක්ෂ්මී මෑණියන්ගේ ආශිර්වාදයෙන් අද රාත්‍රියේ සඵල වෙන්න කියලා දේවකතා YouTube නාලිකාවේ අපි හදවතින්ම ප්‍රාර්ථනා කරනවා. ඒ වගේම මේ වගේ වටින වීඩියෝ හැමදාම ඔයාලට ගේන, ලක්ෂ 7.5කට අධික දෙස් විදෙස් ප්‍රේක්ෂක සංඛ්‍යාවක් දිනපතා නරඹන දේවකතා YouTube නාලිකාව ඔයා තාමත් සබස්ක්‍රයිබ් කරලා නැත්නම්, දැන්ම අපිව සබස්ක්‍රයිබ් කරලම මෙතැන් සිට මන්ත්‍රය ශ්‍රවණය කිරීම ආරම්භ කරන්න. वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां। तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां। विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं। बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां। तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां। विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं। बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थाम्। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां। तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बुनदाभां तेजोरूपं कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानां विद्यां शक्तिं सकलजननीं विष्णुवामाङ्गसंस्थां।